ॐ शुक्लांबरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। गुरुब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरः गुरुः साक्षात् परब्रह्म तस्मै श्री गुरवे नमः। सरस्वती नमस्तुभ्यं वरदे कामरूपिणी विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा। पीताम्बरं करविराजितशङ्खचक्रं कौमोदकी सरसिजं करुणासमुद्रं राधासहायमतिसुन्दरमन्दहासं वातालयेशमनिशं स्तुतिभावयामि। अथ श्रीमन्नारायणीयं प्रथमं दशकं श्रीभगवन्महिमानुवर्णनम् सान्द्रानन्दावबोधात्मकमनुपमितं कालदेशावधिभ्यां निर्मुक्तं नित्यमुक्तं निगमशतसहस्रेण निर्भास्यमानम् अस्पष्टं दृष्टमात्रे पुनरुरुपुरुषार्थात्मकं ब्रह्म तत्त्वं तत्तावद्भाति साक्षात् गुरुपवनपुरे हन्तभाग्यञ्जनानाम् एवं दुर्लभ्य वस्तुन्यपि सुलभतया हस्तलब्धे यदन्यत् तन्वा वाचा धिया वा भजति पदजनक्षुत्रतैव स्फुटेयम् एते तावत् त्वयन्तु स्थिरतरमनसा विश्वपीडापहत्यै निःशेषात्मानमेनं गुरुपवनपुराधीशमेवाश्रयामः। सत्त्वय्यत्तत्पराभ्यामपरिकलनतो निर्मलं तेन तावत् भूतैर्भूतेन्द्रियैस्तेव पुरिति बहुशः श्रूयते व्यासवाक्यम् तत्स्वच्छत्वाद्यदच्छादितपरसुखचिद्गर्भनिर्वासरूपम् तस्मिन् धन्यारमन्ते श्रुतिमतिमधुरे शुग्रहे विग्रहे ते निष्कम्पे नित्यपूर्णे निरवधि परमानन्द पीयूषरूपे निर्लीनानेकमुक्तावलिसुभगतमे निर्मल ब्रह्म सिन्धौ कल्लोलोल्लासतुल्यं खलु विमलतरं सत्त्वमाहुस्तदात्मा तस्मान्नो निष्कलस्त्वं सकल इति वचस्त्वत्कलास्वेव भूमन् निर्व्यापारोऽपि निष्कारणमज भजसे यत्क्रियामीक्षणाख्यां तेनैवोदेति लीना प्रकृतिरसति कल्पापि कल्पादिकाले तस्या संशुद्धमंशं कमपि तमतिरोधायकं सत्वरूपं सत्वं धृत्वा दधासि स्वमहिम विभवा कुण्ठ वैकुण्ठरूपम् तत्ते प्रत्यक्रधाराधर ललितकला यावली केलिकारं लावण्यस्यैकसारं सुकृति जनदृशां पूर्णपुण्यावतारम् लक्ष्मी निःशङ्गलीला निलयनममृतस्यन्द सन्तोहमन्तः सिञ्जत् सञ्चिन्तकानां वपुरनुकलये मारुतागारनाथ कष्टाते सृष्टिचेष्टा भौतर भवके तावः जीवभाजाम् इत्येवं पूर्वमालोचितमजितमया नैव मद्याभिजाने नो चेत् जीवाक्कतौ वा मधुरतरमितं त्वत्वपुष्चित्रसाद्रं नेत्रैश्रोत्रैश्च पीत्वा परमरससुधाम्भोधि पूरेरमेरन् नम्राणां सन्निधत्ते सततमपि पुरस्तैरनभ्यर्थितानभ्यर्थान् कामानजस्रं वितरति परमानन्दसान्द्राङ्गतिं च इत्तन्निःशेषलभ्यो निरवधिकफलः
पारिजातो हरे त्वं क्षुत्रन्तं चक्रवाटी तृणमभिलषति व्यर्थमर्तिव्रजोऽयम् कारुण्यात् काममन्यं तदति खलु परे स्वात्मतस्त्वौ विशेषात् ऐश्वर्यादीशते न्ये जगति परजने स्वात्मनोऽपीश्वरस्त्वं त्वय्युच्चैरारमन्ति प्रतिपदमधुरे चेतनास्फीतपाग्याः वञ्चात्मा रामये वेत्यतुलगुणगणाधार शौरे नमस्ते ऐश्वर्यं शङ्करादीश्वर विनियमनं विश्वतेजोहराणां तेजस्संहारि वीर्यं विमलमपि यशो निःस्पृहैश्चोपगीतम् अङ्गासङ्गा सदा श्रीरखिलविदसिन क्वापि ते सङ्गवार्ता तत्त्वाताकारवासिन् मुरहर भगवच्छब्दमुख्याश्रयोऽसि इति श्रीमन्नारायणीये भगवन्महिमानुवर्णनं नाम प्रथमं दशकं समाप्तं नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते अथ द्वितीयं दशकं श्रीभगवद्रूपवर्णनं सूर्यस्पर्धिकिरीटमूर्ध्वतिलक प्रोद्भासि फालान्तरं कारुण्याकुलनेत्रमार्द्रहसितोल्लासं सुनासापुटं गण्डोद्यन्मकराभकुण्डलयुगं गण्डोज्ज्वलत्कौस्तुभं त्वत्रूपौवनमाल्यहारपटल श्रीवत्सदीप्रं भजे केयूराङ्गदकङ्कणोत्तममहारत्नाङ्गुलीयाङ्कित श्रीमद्बाहुचतुष्कसङ्गतगता शङ्खारि पङ्केरुहां काञ्चित् काञ्चन काञ्चिलाञ्छितलसत्पीताम्बरालम्बिनी आलम्बे विमलाम्बुजद्युतिपदां मूर्तिं तवार्तिच्छितम् यत्रैलोक्यमहीयसोऽपि महितं सम्मोहनं मोहनात् कान्तं कान्तिनिधानतोऽपि मधुरं माधुर्यधुर्यादपि सौन्दर्योत्तरतोऽपि सुन्दरतरं त्वत्रूपमाश्चर्यतोऽप्याश्चर्यं भुवनेन कस्य कुतुकं पुष्णाति विष्णो विभो तत्तादृङ्मथुरात्मकं तव वपुः सम्प्राप्य सम्पन्मयी सा देवी परमोत्सुका चिरतरन्नास्ते स्वभक्तेष्वपि तेनास्यापदकष्टमच्युत विभो त्वत्रूपमानोज्ञप्तप्रेमस्थैर्यतमयाद चापलफला चापल्यवार्तोदभूत् लक्ष्मीस्तावकरामणीयकहृतैवेयं परेष्वस्तिरेत्य स्मिन्नन्यदपि प्रमाणमधुना वक्ष्यामि लक्ष्मीपते ये त्वध्यानगुणानुकीर्तनरसासक्ता हि भक्ता जनाः तेष्वेषा वसति स्थिरैव दयितप्रस्तावदत्तादरा एवं भूतमनुज्ञतान वसुधा दिश्यन्त सन्दोहनम् त्वत्रूपं परचित्रसायनमयं चेतोहरं शृण्वताम् सद्यः प्रेरयते मदिं मतयते रोमाञ्चयत्यङ्गकम् व्यासिञ्चत्यपि शीतपाश्वविसरैरानन्दमूर्च्छोद्भवैः एवं भूततया हि भक्त्यपिहितो योगस्य योगत्वयात् कर्मज्ञानमयात् पुरुषोत्तमतरो योगीश्वरैर्गीयते सौन्दर्यैकरसात्मके त्वयि खलु प्रेम प्रकर्षात्मिका भक्तिर्निश्रममेव विश्वपुरुषै लभ्या रमावल्लभ निष्कामन्नियतस्त्वद धर्मचरणं यत्कर्म योगाभितं तत्तूरेत्यपलय्यतौपनिषदज्ञोप्ना ज्ञानोपलप्यं पुनः तत्त्वव्यक्ततया सुदुर्गमतरं चित्तस्य तस्मात् विभो त्वत्प्रेमात्मकभक्तिरेव सततं स्वादीयसी श्रेयसी अत्यायासकराणि कर्मपटलान्याश्चर्यनिर्यन्मलाः
गोधे भक्तिपदेऽर्थवाप्युचिततामायान्ति किं तावता क्लिष्ट्वा तर्कपथे परन्तव वपु ब्रह्माख्यमन्ये पुनः चित्तात्रत्वं वृते विचिन्त्य बहुभिः सिद्ध्यन्ति जन्मान्तरैः त्वद्भक्तिस्तु कथारसामृतझरी निर्मज्जनेन स्वयं सिद्ध्यन्ति विमलप्रबोधपदवीमक्लेशतस्तन्वती सद्यसिद्धिकरी जयत्ययि विभो सैवास्तु मे त्वत्पदप्रेम प्रौढिरसाद्ररात्रिगतरं वातालयातीश्वरः इति श्रीमन्नारायणीये श्री भगवत् रूप वर्णनं नाम द्वितीयं दशकं समाप्तं नारायणाखिल गुरो भगवन्नमस्ते नारायणाखिल गुरो भगवन्नमस्ते अथ तृतीयं दशकं भक्तस्वरूप वर्णनं भक्ति प्रार्थना च पठन्तो नामानि प्रमद भर सिन्धौ निपतिताः स्मरन्तो रूपन्ते वरद कथयन्तो गुणकथाः चरन्तो ये भक्तास्त्वयि खलु रमन्ते परममोन् अहं धन्यान् मन्ये समधिगत सर्वाभिलषितान् गतक्लिष्टं कष्टं तव चरणसेवारसभलेभ्यनासक्तं चित्तं भवति पदविष्णो कुरु दयां भवत्पादाम्भोज स्मरणरसिको नाम निवहान् अहं गायं गुहचन विवत्स्यामि विजने कृपा ते जाता चेत् किमिव न हि लभ्यन्तनुभृतां मदीयक्लेशौघ प्रशमनदशा नाम कियती न केलोऽस्मिन् न निशमैलो शोकाभिरहिताः भवद्भक्ता मुक्ताः सुखगतिमसक्ता विदधते मुनिप्रौढारूढा जगति खलु कूडात्मगतयः भवत्पादाम्भोजस्मरणविरुजो नारदमुखाः शरन्तीश स्वैरं सतत परिनिर्बाध परचित् सदानन्दात्वैद प्रसर परिमग्ना किमपरम् भवत्भक्तिस्पीता भवतु मम सैव प्रशमये अशेषक्लेशौखन्न खलु हृदि सन्देह कणिका न चेत् व्यासस्योक्तिस्तव च वचनन्नैकमवचः भवेन्मिथ्यारथ्या पुरुषवचनप्रायमखिलम् भवद्भक्तिस्तावत् प्रमुखमधुरा त्वद्गुणरसात् किमप्यारूढा चेदखिल परिताप प्रशमनी पुनश्चान्ते स्वान्ते विमल परिबोधोदयमिलन् महानन्दाद्वैतं दिशति किमतः प्रार्थ्यमपरम् विधूय क्लेशान् मे कुरु चरणयुग्मन् धृतरसम् भवत्क्षेत्र प्राप्तौ करमपि च ते पूजनविधौ भवन्मूर्त्यालोके नयनमथते पादतुलसी परिघ्राणे घ्राणं श्रवणमपि ते चारुचरिते प्रभूदादिव्यादिप्रसभचलिते मामकहृदि त्वदीयन्तरूपं परमसुखचिद्रूपमुदीयात् उदञ्जत्रोमाञ्चोकलितबहुहर्षाश्रुनिवहः यथा विस्मर्यासं दुरुपशमपीडा परिभवान् मरुद्गेहादीशत्वयि खलु पराञ्चोऽपि सुखिनः भवत्स्नेही सोऽहं सुबहु परितप्ये च किमितम् अकीर्तिस्ते मा भूत्वरद कद भारं प्रशमयन् भवद्भक्तोत्तंसं झटिति कुरु मां कंसदमन किमुक्तैर्भूयोभिस्तव हि करुणा यावतुदीयातहन् तावद्देव प्रहित विविधार्थ प्रलपितः पुरक्लृप्ते पादे वरद तव नेष्यामि दिवसान् यथाशक्ति व्यक्तन् नतिनुति निषेवा विरचयन् इति श्रीमन्नारायणीये भक्तस्वरूपवर्णनं भक्ति प्रार्थना चेति तृतीयं दशकं समाप्तं नारायणाखिल गुरो भगवन्नमस्ते नारायणाखिल गुरो भगवन्नमस्ते अथ
चतुर्थं दशकम् अष्टाङ्गयोगवर्णनं योगसिद्धिवर्णनं च कल्यतां मम कुरुष्व तावतीं कल्यते भवतुपासनय्यया स्पष्टमष्टविधयोगचर्यया पुष्टया श्रुतव तुष्टिमाप्नुयाम् ब्रह्मचर्य दृढदादिवीर्यमैराप्लवादि नियमैश्च पाविताः कुर्महे दृढममी सुखासनं पङ्कजात्यमपि वा भवत्पराः तारमन्तरनुचिन्त्य सन्ततं प्राणवायुमभियम्य निर्मलाः इन्द्रियाणि विषयादथापहृत्या स्महे भवतुपासनोन्मुखाः अस्फुटेव पुषिते प्रयत्नतः धारयेम दिशनां मुहुर्मुहुः तेन भक्तिरसमन्दरात्तताम् उद्वमे हेम भवतं कृचिन्तकाः विस्फुटावयवभेदसुन्दरं त्वत्वपुः सुचिरशीलनावशात् आश्रमं मनसि चिन्तयामहे ध्यानयोगनिरतास्त्वदाश्रयाः ध्यायतां सकलमूर्तिमीदृशीं उन्मिषन् मथुरता हृदात्मनां सान्द्रमोदरसरूपमान्तरं ब्रह्मरूपमयि तेव भासते तत्समास्तवदनरूपिणीं स्थितिं त्वत्समाधिमयि विश्वनायक आश्रिताः पुनरतः परिच्यु दौवारभेमहि च दारणातिकम् इत्थमप्यसन निर्भरोल्लसत् त्वत्परात्मसुखकल्पितोत्सवाः मुक्तभक्तकुलमौलिताङ्गताः सञ्चरेम शुकनारदादिवत् त्वत्समाधिविजये तु यः पुनर्मक्षुमोक्षरसिकक्रमेण वा योगवश्यमनिलं षडाश्रयैरुन्नयत्य च शुषुम्नया शनैः लिङ्गतेऽहमपि सन्ध्यजन्नतः नीयते त्वयि परे निराग्रहः ऊर्ध्वलोककुतुकी मूर्ततः सार्धमेव करणैर्निरीयते अग्निवासरवलर्क्षपक्षकैरुत्तरायणजुषा च दैवतैः प्रापितोरविपत्तं भवत्परः मोदवान् ध्रुवपदान्तमीयते आस्थितोत्तमहरालये यदा शेषवक्त्रदहनोष्मणार्थ्यते ईयते भवतु पार्श्वयस्तथा वेदसः पदमदः पुरैव वा तत्र वा तव पदेऽथवा वसन् प्राकृतप्रलययेति मुक्ततां स्वेच्छया खलु पुरा विमुच्यते सौविभिद्य जगदण्डमोजसा तस्य चक्षिति पयो महो निलत्यो महत्प्रकृतिसप्तकावृतिः तत्तदात्मकतया विशन् सुखी याति ते पदमनावृतौ विभो अर्चिरातिगतिमीतृशौ व्रजन् विच्युदिन्न भजते जगत्पते सच्चिदात्मक भवद्गुणोदयान् उच्चरन्तमनिलेश पाहि माम् इति श्रीमन्नारायणीये अष्टाङ्गयोगवर्णनं योगसिद्धिवर्णनं चेति चतुर्थं दशकं समाप्तं नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते अथ पंचमं दशकं विराट पुरुषोत्पत्तिवर्णनं व्यक्ताव्यक्तमिदन्न किञ्चित् भवत् प्राक्प्राकृतप्रक्षये मायायां गुणसाम्यरुद्धविकृतौ त्वय्यागतायाल्लयम् नो मृत्युश्च तदामृतं च समभून्नान्भून् रात्रे स्थितिः तत्रैकस्त्वमसिष्यथा किल परानन्दप्रकाशात्मना कालकर्म गुणाश्च जीवनिवहा विश्वं च कार्यं विभो चिल्लीलारतिमेयुषि त्वयि तदा निर्लीनतामाययुः तेषान्नैव वदन्त्यसत्त्वमयि भो शक्त्यात्मना तिष्ठताम् नो चेत् किं गगनप्रसूनसदृशां भूयो भवेत् सम्भवः एवं च द्विपरार्थकालविगता वीक्षांसि सृक्षात्मिकाम्
बिभ्राणे त्वयि चुक्षुभे त्रिभुवनी पावाय माया स्वयं मायादः खलु कालशक्तिरखिला दृष्टं स्वभावोऽपि च प्रादुर्भूय गुणान् विकास्य विदतुस्तस्या सहायक्रिया माया सन्निहितो प्रविष्ट वपुषा साक्षीति गीतो भवान् वेदैस्तां प्रतिबिम्बतो विविशिवान् जीवोऽपि नैवापरः कालादिप्रतिबोधिता च भवता संज्योतिता च स्वयं माया सा खलु बुद्धितत्त्वमसृजत् योऽसौ महानुच्यते तत्रासौ त्रिगुणात्मकोऽपि च महान् सत्त्वप्रधान स्वयं जीवेऽस्मिन् खलु निर्विकल्पमहमित्युद्बोधनिष्पादकः चक्रेऽस्मिन् सविकल्पबोधकमहत् तत्त्वं महान् खल्वसौ सम्पुष्टं त्रिगुणैस्तमोदिबहुलं विष्णो भवत्प्रेरणात् सोऽहं च त्रिगुणक्रमा त्रिविधधामा साध्य वैकारिकः भूयस्तैजस तामसा विधिभवन्नाद्येन सात्त्वामना देवानिन्द्रियमानिनो कृतदिशा वातार्कपाश्यस्विनः मन्नीन्द्राच्युतमित्रकान् विदुवितिश्रीरुद्र शारीरकान् भूमन्मानसबुद्धयं कृतिमिलच्चित्ताख्यवृत्त्यन्वितं तच्चान्दकरणौ विभो तव फलात् सद्वांश एवासृजत् जातस्तैज सतो दशेन्द्रियगण तत्तामसा सांशात् पुनः तन्मात्रं नभसो मरुत्पुरपते शब्दो जनित्वत्फलात् शब्दात् व्योम ततः ससर्जित विभो स्पर्शन्ततो मारुतम् तस्मात् रूपमतो महोऽथ चरसं तोयं च गन्धं मही एवं माधव पूर्वकलनादात् आद्यात्य धर्मान्वितम् भूतक्राममिमं त्वमेव भगवन् प्राकाशयस्तामसात् एते भूतगणास्तथेन्द्रियगणा देवाश्च जाताः पृथक् नोषे कुर्भुवनाण्डनिर्मितिवितौ देवैरमीभिस्तदा त्वन्नानाविदशुक्तिभिर्नूदगुणस्तत्त्वान्यमून्याविशन् चेष्टाशक्तिमुदीर्य तानि घटयन् हैरण्यमण्डव्यताः अण्डन् तत्खलु पूर्वसृष्टसलिले तिष्ठत्सहस्रं समाः निर्बिन्धन्न कृदाश्चतुर्दश जगद्रूपौ विराडाह्वयं साहस्रैकरपादमूर्धनिवहै निःशेष जीवात्मकः निर्भातोऽसि मरुत्पुराधिपसमां त्रायस्व सर्वामयात् इति श्रीमन्नारायणीये विराट पुरुषोत्पत्ति वर्णनं नाम पंचमं दशकं समाप्तं नारायणाखिल गुरो भगवन् नमस्ते नारायणाखिल गुरो भगवन् नमस्ते अथ षष्ठं दशकं विराट देहस्य जगदात्म वर्णनम् एवं चतुर्दश जगन्मयताङ्कतस्य पातालमीश तव पादतलौ वतन्ति पादोर्ध्वदेशमपि देवरसातलन्ते पुल्भद्वयं खलु महातलमद्भुतात्मन् जङ्गे तलातलमथो सुतलं च जानु किञ्चोरुभागयुगलौ वितलातले द्वे शोणीतलं जगनमम्बरमङ्गनाभिः वक्षस्य चक्रनिलयस्तव चक्रपाणे ग्रीवामहस्तव मुखं च जनस्तपस्तु फालं शिरस्तव समस्तमयस्य सत्यम् एवं जगन्मयतनो जगदाश्रितैरप्यन्यैर्निबद्धवपुषे भगवन्नमस्ते त्वद्ब्रह्मरन्ध्र पदमीश्वर विश्वगन्त छन्दांसि केशव घनस्तव केशपाशाः उल्लासि चिल्लियुगलं गृहिणस्य गेहं पक्ष्माणि रात्रिदिवसौ सविता च नेत्रे
निःशेष विश्वरचना च कटाक्ष मोक्षः कर्णौ दिशोऽश्वियुकलं तव नासिके द्वे लोभद्रवे च भगवन्नतरोत्तरोष्टौ तारागणाश्च रतनाश्च मनश्च दंश्रा माया विलासहसितं स्वसितं समीरः जिह्वा जलौ वचनमीश शकुन्तपङ्क्तिः सिद्धादयस्वरगणा मुखरन्ध्रमग्ने देवा भुजास्तनयुकं तव धर्मदेव पृष्ठं त्वधर्म इह देव मनःसुधांशु व्यक्तमेव हृदयाम्बुजमम्बुजाक्ष कुक्षिः समुद्रनिवहा वसनन्तु सन्ध्ये शेभः प्रजापतिरसौ विष्णौ च मित्रः शोणिस्थलं मृगगणाः पदयोर्नखास्ते हस्त्युश्चरैः सैन्धवमुखागमनन्तु कालः विप्रादिवर्णभवनौ वदनाब्जबाहु चारूरु युग्मचरणं करुणाम्बुधेते संसारचक्रमयि चक्रधर क्रियास्ते वीर्यं महासुरगणोऽस्थिकुलानि शैलाः नाट्यः सरित्समुद्यस्तरवश्यरोम जीयाति तौ वपुरनिर्वचनीयमीश ईदृग्जगन्मयवपुस्तव कर्म भाजां कर्मावसानसमये स्मरणीयमाहुः तस्यान्तरात्मवपुषे विमलात्मनेते वातालयाधिपनमोऽस्तु निरुन्धिरोगान् इति श्रीमन्नारायणीयं विराट्देहस्य जगतात्म वर्णनं षष्ठं दशकं समाप्तं नारायणाखिल गुरो भगवन्नमस्ते नारायणाखिल गुरो भगवन्नमस्ते अथ सप्तमं दशकम् हिरण्यगर्भोत्पत्तिवर्णनं वैकुण्ठदर्शनं च एवं देव चतुर्दशात्मक जगद्रूपेण जातः पुनः तस्योध्वं खलु सत्यलोकनिलये जातोऽसि धाता स्वयं यं शंसन्ति हिरण्यगर्भमखिल त्रैलोक्यजीवात्मकं यो भूत्पीतरजो विकार विकसन्नाना शिश्रुषा रसः सोऽयौ विश्व विसर्गतत्तहृदयः सम्पश्यमानः स्वयं बोधं कल्वनवाप्य विश्वविषयं चिन्ताकुलस्तस्थिवान् तावत् त्वं जगतां पतेत पतपेत्येवं हि वैहायसीं वाणीमेनमशिश्रवः श्रुतिसुखां कुर्वन्तपः प्रेरणां कोऽसौ मामवद पुमानिति जला पूर्णे जगन्मण्डले दिक्षुद्वीक्ष्य किमप्यनीक्षितवता वाक्यार्थमुत्पश्यता दिव्यौ वर्षसहस्रमात तपसा तेन त्वमाराधितः तस्मै दर्शितवान् स्वनिलयौ वैकुण्ठमेकाद्भुतम् माया यत्र कदापि नु विकुरुते भादे जगद्भ्यो बहिः शोकक्रोधविमोहसाध्वसमुखा भावास्तु दूरं गताः सान्द्रानन्दझरी च यत्र परं ज्योतिः प्रकाशात्मके तत्ते धाम विभावितौ विजयते वैकुण्ठरूपौ विभो यस्मिन्नाम चतुर्भुजा हरिमणिश्यामा दातत्विषः नानाभूषणरत्नदीपिततिशो राजद्विमानालयाः भक्तिप्राप्त तथा विधोन्नतपदा दीव्यन्ति दिव्या जनाः तत्ते धाम निरस्त सर्वशमलौ वैकुण्ठरूपं जयेत् नानादिव्यवधूजनैरभिवृता विद्युल्लता तुल्यया विश्वोन्मादन हृद्यगात्ररतया विद्योदिता शान्तरा त्वत्पादाम्बुजशौरभैककुतुकाल्लक्ष्मीः स्वयं लक्ष्यते यस्मिन् विस्मयनीय दिव्यविभवन् तत्ते पदं देहि मे तत्रैवं प्रतिदर्शिते निजपते रत्नास नात्यासितं भास्वत्कोटिलसत्किरीटकटकात्या कल्पदीप्ताकृति श्रीवत्साङ्गितमातकौस्तुभमणिच्छायारुणं कारणं विश्वेशान्तवरूपमैक्षतवितिस्तत्ते विभो भातु मे
कालाम्भोदकलाय कोमलरुचि चक्रेण चक्रन्दिशाम् आवृण्वानमुदारमन्दहसि तस्यन्तप्रसन्नाननम् राजत्कम्बुकदारि पङ्कजरधर श्रीमद्भुजामण्डलम् षष्ठुस्तुष्टिकरौ वपुस्तव विभो मद्रोगमुद्वासयेत् दृष्ट्वा संवृत संभ्रम कमल भूस्त्वत्पादपाथोरुहे हर्षावेशव सौगदो निपतितः प्रीत्या कृतार्थी भवन् जानास्येव मनीषितं मम विभो ज्ञानन्ततापादय त्वयिदात्वैदपवत्स्वरूप परमित्याचष्ट तन्त्वां भजे आदाम्रे चरणे विनम्रमथतं हस्तेन हस्ते स्पृशन् बोधस्ते भविता न सर्गविधिर्बन्धोऽपि सञ्जायते इत्याभाष्य गिरं प्रतोष्य नितरान् तच्चित्तगूढस्वयं सृष्टौ तं समुदैरयः स भगवन्नुल्लासयोल्लाघता इति श्रीमन्नारायणीये हिरण्यगर्भोत्पत्तिवर्णनं वैकुण्ठदर्शनं चेति सप्तमं दशकं समाप्तं नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते अथ अष्टमं दशकं प्रलयवर्णनम् एवं तावत् प्राकृतप्रक्षयान्ते ब्राह्मे कल्पे यादिमे लब्धजन्मा ब्रह्मा भूयस्त्वत्त एवाप्यवेदान् सृष्टिं चक्रे पूर्वकल्पोपमानां सोऽयं चतुर्युगसहस्रमितान्यहानि तावन्निदाश्चरजनिर्बहुशो निनाय निद्रात्यसौ त्वयि निलीय समं स्वसृष्टैः नैमित्तिकप्रलयमाहुरतोऽस्य रात्रिम् अस्मादृशां पुनरहर्मुखकृत्य तुल्यां सृष्टिं करोत्यनुदिनं स भवत्प्रसादात् प्राग्ब्राह्मकल्पजनुषां च परायुषां तु सुप्तप्रबोधनसमास्ति तदा विसृष्टिः पञ्चाशदप्तमधुना स्ववयोऽर्थरूपम् एकं परार्थमधिवृत्य हि वर्ततेऽसौ तत्रान्द्यरात्रिजनितान् कथयामि भूमन् पश्चात्तिनावतरणे च भवद्विलासान् थिनावसानेऽथ सरोजयोनिः सुषुप्तिकामस्त्वयि सन्निलिल्ये जगन्ति च त्वज्जठरं समीयुः तदेदमेकार्णवमास विश्वं तवैव वेशे पणिराजिशेषे जलैकशेषे भुवने स्मशेषे आनन्दसान्द्रानुभवस्वरूपः स्वयोगनिद्रा परिमुद्रितात्मा कालाख्यशक्तिं प्रलयावसाने प्रबोधयेत्यादिशताखिलाधौ त्वया प्रसुप्तं परिसुप्तशक्तिव्रजेन तत्राखिल जीवधाम्ना चतुर्युगाणां च सहस्रमेवं त्वयि प्रसुप्ते पुनरद्वितीये कालाख्यशक्तिः प्रथमः प्रबुद्धा प्राबोधयत्वां किल विश्वनाथ विबुध्य च त्वं जलगर्भशायिन् विलोक्य लोकानखिलान् प्रलीनान् तेष्वेव सूक्ष्मात्मतया निजान्तस्थितेषु विश्वेषु तदात दृष्टिम् ततस्त्वदीया तयिनाभिरन्ध्रात् उदञ्जितं किञ्चन दिव्यपद्मं निलीननिःशेषपदार्थमाला संक्षेपरूपं मुकुलायमानं तदेतदम्भोरुकः कुट्मलन्ते कलेबरात्तोयपथे प्ररूढं बहिर्निरीतं परिदस्फुरद्भिः स्वधामभिर्वान्तमलन्यकृन्तत् संफुल्लपत्रे नितराव विचित्रे तस्मिन् भवद्वीर्यधृते सरोजे सपद्मजन्मा विधिरा विरासीत् स्वयं प्रबुद्धाखिलवेदराशिः अस्मिन् परात्मन्ननुपाद्मकल्पे त्वमित्थमुत्ता पिदमत्थयोनिः अनन्तभूमा मम रोगराशिं निरुन्धिवातालयवास विष्णो इति श्रीमन्नारायणीये प्रलयवर्णनम्
नाम अष्टमं दशकं समाप्तं। नारायणाखिलगुरो भगवन्नमस्ते, नारायणाखिलगुरो भगवन्नमस्ते। अथ नवमं दशकं जगत्सृष्टिवर्णनं। स्थितः स कमलोद्भवस्तव हि नाभिपङ्केरुहे, कुतस्विदिदमम्बुदौदितमित्यनालोकयन् तदीक्षणकुतूहलात् प्रतिदिशौ विवृताननं ननः चतुर्वदनतामगात्मिक सतष्टदृष्ट्यं भुजां महार्णवविघूर्णितं कमलमेव तत्केवलं विलोक्य तदुपाश्रयन् तव तनुं तु नालोकयन् क एष कमलोदरे महति निस्सहायो ह्यहं कुतस्त्विदितममम्बुजं समजनीति चिन्तामगात् अमुष्य हि सरोरुह किमपि कारणं सम्भवेत् इति स्म कृतनिश्चयः स खलु नालरन्ध्रात्मना स्वयोगफलविद्यया स्म वरूढवान् प्रौढतिः त्वदीयमतिमोहनं न तु कलेबरं दृष्टवान् ततः सकलनालिका विवरमार्गको मार्गयन् प्रयस्य शतवत्सरं किमपि नैव सन्तुष्टवान् निवृत्य कमलोदरे सुखनिषन्न एकाग्रधीः समाधिफलमादथे भवदनुग्रहै काग्रही शतेन परिवत्सरैर्धृतसमाधिबन्धोल्लसत् प्रबोधविशतीकृतः स खलु पद्मिनी सम्भवः अदृष्टचरमद्भुतं तव हि रूपमन्दर्दृशा व्यचष्ट परितुष्टदीर्भुजगभोग भागाश्रयम् किरीटमुकुटोल्लसत्कटकहारकेयूरयुग्मणिस्फुरितमेकलं सुपरिवीतपीताम्बरम् कलाय कुसुमप्रभं कलतलोल्लस सत्कौस्तुभं वपुस्ततै भावये कमलजन्मने दर्शितं श्रुतिप्रकदर्शितप्रचुरवैभव श्रीपते हरे जय जय प्रभो पदमुपैषितिष्ट्यादृशो कुरुष्व धियमाशु मे भुवन निर्मितौ कर्मठाम् इति गृहिणवर्णितस्वगुणपां हिमा पाहि मां लभस्व भुवनत्रयी रचन दक्षतामक्षतां युहाणमदनुग्रहं कुरु तपश्च भूयो विदे भवत्किल साधनी मयि च भक्तिरत्युत्कटेत्युदीर्य गिरमादधा मुदितचेतसौ वेधसम् शतं कृततपास्ततः स खलु दिव्य संवत्सरान् अवाप्य च तपोबलं मतिफलं च पूर्वाधिकम् उदीक्ष्य किल कंपितं पयसि पंकजौ वायुना भवद्बलविजृम्भितः पवनपाथसि पीतवान् तवैव कृपया पुनः सरसिजेन तेनैव सह प्रकल्प्य भुवनत्रयीं प्रववृते प्रजा निर्मितौ तथाविध कृपाफरो कुरु मरुत्पुराधीश्वर त्वमासु परिपाहि मां गुरुदयोक्षितैरीक्षितैः इति श्रीमन्नारायणीये जगत्सृष्टिवर्णनं नाम नवमं दशकं समाप्तं। नारायणाखिलगुरो भगवन्नमस्ते, नारायणाखिलगुरो भगवन्नमस्ते। अथ दशमं दशकं सृष्टिवैविध्यवर्णनं वैकुण्ठवर्ति तपलोऽथ भवत्प्रसादात् अम्भोजयो निरसृजत् किल जीवदेहान् स्तास्तूनि पूरुहमयानि तथा तिरश्चा जातिर्मनुष्यनिवहानपि देवभेतान् मिथ्याग्रहास्मि मिमतिरागविको भीतिः अज्ञानवृत्तिमिति पञ्चविधां सृष्ट्वा उद्दामतामसपदार्थविधानधूनः तेने त्वदीयचरणस्मरणौ विशुद्ध्यै तावत् ससर्ज मनसा सनकं सनन्तं भूयः सनातनमुनिं च सनत्कुमारं ते सृष्टिकर्मणि तु तेन नियुज्यमानात्
त्वत्पादभक्तिरसिका जगृहुर्नवाणीं तावत् प्रकोपमुदितं प्रतिरुन्धतोऽस्य भ्रूमध्यतो जनिमृढो भवते गदेशः नामानि मे कुरु पदानि च हा विरिञ्चेत्यादौ रुरोध किल तेन स रुद्रनामा एकादशाह्वयतया च विभिन्नरूपं रुद्रौ विधाय दयिता वनिताश्च दत्त्वा तावन्त्य तत्त च पदानि भवत्प्रणुन्नः प्राह प्रजा विरचनाय च सादरन्तं रुद्राभिसृष्टभयता कृतिरुद्रसङ्कसम्पूर्यमाण भुवनत्रयभीतचेताः मामा प्रजा सृजत पश्चरमङ्गलायेत् याचष्टतं कमलभूर्भवतीरितात्मा तस्याथ सर्गरसिकस्य मरीचिरत्रि तत्राङ्गिराक्रतुमुनिः पुलः पुलस्त्यः अङ्गादजायत भृगुश्च वसिष्ठतक्षौ श्रीनारदश्च भगवन् भवतङ्घ्रिदासः धर्मादिकानभिसृ जन्नथ कर्तमञ्च वाणीर्विधाय वितिरङ्गज सङ्कुलो भूत् त्वद्बोधितैः स नगतक्षमुखैस्तनूजैः उद्बोधितश्च विरराम तमो विमुञ्चन् वेदान् पुराणनिवहान् अपि सर्वविद्याः कुर्वन् निजान् गगणात् चतुराननोऽसौ पुत्रेषु तेषु विनिधाय स सर्गवृद्धिम् अप्राप्नुवंस्तव पदाम्बुजमाश्रितो भूत् जानन्नुपायमथ देहमजो विभज्य स्त्रीपुंसभावभजन्म नुदत्वधूभ्यां ताभ्यां च मानुषकुलानि विवर्धयं स्वं गोविन्दमारुतपुरेश निरुन्धिरोगान् इति श्रीमन्नारायणीये सृष्टिवैविध्यवर्णनं नाम दशमं दशकं समाप्तं नारायणाखिल गुरो भगवन्नमस्ते नारायणाखिल गुरो भगवन्नमस्ते अथ एकादशं दशकं सनकादीनाम वैकुण्ठप्रवेशवर्णनं जय विजय शापवर्णनं हिरण्यकशिपु हिरण्याक्षोत्पत्तिवर्णनं च क्रमेण सर्गे परिवर्धमाने कथाभिदिव्यासनगातयस्ते भवद्विलोकाय विकुण्ठलोकं प्रभेदिरे मारुतमन्दिरेश मनोज्ञनैः श्रेयसकाननाद्यैः अनेकवापी मणिमन्दिरैश्च अनूपमन्तं भवतो निकेतं मुनीश्वराः प्रापुरतीतकक्ष्याः भवद्दितृक्षुन् भवनौ विविक्षुन् त्वास्तौ जयस्तान् विजयोऽप्यरुन्धां तेषां च चित्ते पदमापकोपः सर्वं भवत्प्रेरणयैव भूमन् वैकुण्ठलोकानुचितप्रचेष्टौ कष्टौ युवान् दैत्यगतिं भजेतम् इति प्रशब्दौ भवताश्रयौ तौ हरिस्मृतिर्नोस्त्विति नेमदुस्तान् तदेतदाज्ञाय भवानवाप्तः सहैव लक्ष्म्या बहिरम्बुजाक्ष खगेश्वरां सार्पितचारुबाहुः आनन्दयंस्तानभिराममूर्त्या प्रसाद्य गीर्भिस्तुवतो मुनीन्द्रान् अनन्यनाथावथ पार्षदौ तौ संरम्भयोगनभवै स्त्रिभिर्माम् उपेतमित्यात्त कृपन्यगादीः त्वदीयभृत्यावथ काश्यपार्थौ सुरारिवीरा उदितौ दिदत्तौ सन्ध्यासमुत्पादनकष्टचेष्टौ यमौ च लोकस्य यमाविवान्यौ हिरण्यपूर्वः कशिपुः किलैकः परो हिरण्याक्ष इति प्रतीतः उभौ भवन्नाथमशेषलोकं रुषाण्यरुन्धान् निजवासनान्धौ तयोर्हिरण्याक्ष महासुरेन्द्रः रणाय धावन्नवाप्त वैरी भवत्प्रियां क्ष्मां सलिले निमज्य चचार गर्वात् विनदन् गतावान् ततो जलेशात् सदृशं भवन्तं निशम्य पभ्रामकवेशयं स्वां भक्तैकतृष्य स कृपानिधे त्वं निरुन्धिरोगान् मरुथालयेश इति श्रीमन्नारायणीये सनकादीनाम वैकुण्ठप्रवेशवर्णनं जय विजय शापवर्णनं हिरण्यकशिपु हिरण्याक्षोत्पत्तिवर्णनं चेति एकादशं दशकं समाप्तम्
नारायणाखिल गुरो भगवन्नमस्ते नारायणाखिल गुरो भगवन्नमस्ते अथ द्वादशं दशकं वराहावतारवर्णनं भूम्युत्तरवर्णनं च स्वायम्भुवो मनुरथो जनसर्गशीलः दृष्ट्वा महीमसमये सलिले निमग्नां षष्ठारमापचरणं भवतङ्घ्रिसेवा तुष्टाशयं मुनिजनैः सह सत्यलोके कष्टं प्रजा सृजति मय्यव निर्निमग्ना स्नानं सरोज भव कल्पय तत्प्रजानाम् इत्येवमेष गथितो मनुना स्वयंभूः अम्भोरुहाक्ष तव पादयुगौ व्यचिन्तित् हा हा विभो जलमहन् न्यपिबं पुरस्तात् अद्यापि मज्जति मही किमहं करोमि इत्थं त्वदङ्घ्रियुगलं चरणै यतोऽस्य नासापुडात् सम्भवः शिशुकोलरूपी अङ्गुष्ठमात्रवपुरुत्पतितः पुरस्तात् भूयोत कुम्भिसदृशः समर्जृम्भतास्त्वम् अभ्रे तथाविधमुदीक्ष्य भवन्तमुच्चैः विस्मेरतां वितिरगात् सहसूनुभिस्वैः कोऽसावचिन्त्य महिमा किटियुत्थितो मे नासापुटात् किं भवेत् जितस्य माया इत्थौ विचिन्तयति धातरि शैलमात्रः सद्यो भवन् किल जगर्जितघोरघोरम् तन्ते निनादमुपकर्ण्य जनस्तपस्थाः सत्यस्थिताश्च मुनयो नुनुर्भवन्तं तत्स्तोत्रहर्षुलमनाः परिणत्य भूयः तोयाशयौ विपुलमूर्तिरवातरस्त्वम् ऊर्ध्वप्रसारि परिधूम्रविधूतरोमो प्रोत्क्षिप्तवालधिरवाङ्मुखघोरगोणः तूर्णप्रदीर्णजलतः परिपूर्णदक्ष्णा स्तोत्रोन्मुनीन् शिशिरयन्नवतेरिधत्वम् अन्तर्जलन् ततनुसङ्कुलनक्रचक्रं भ्राम्यत्तिमिङ्गिलकुलं कलुषोर्मिमालम् आविश्य भीषणरवेण रसातलस्ताम् आकम्पयन् वसुमतीं मगवेशयस्त्वम् दृष्ट्वा तदैत्यहतकेन रसातलान्ते सौवेशितान् झटिति कूटकिटिर्विभो त्वम् आपातुकानविगणय्य सुरारिकेठान् दंशाङ्कुरेण वसुधा मदता सलीलम् अभ्युद्धरन्नथतरान् दशनाग्रलग्नमुस्ताङ्कुराङ्कितैवातिगभीरवात्मा उद्धूतघोरसलिलाज्जलतेरुतञ्चन् किरीटावराहवपुरीश्वर पाहि रोहात् इति श्रीमन्नारायणीये वराहावतारवर्णनं भूम्युत्तरवर्णनं चेति द्वादशं दशकं समाप्तं नारायणाखिल गुरो भगवन्नमस्ते नारायणाखिल गुरो भगवन्नमस्ते अथ त्रयोदशं दशकं हिरण्याक्षवतवर्णनम् हिरण्याक्षं तावत् वरद भवतन्वेषणपरं चरन्तं सावर्ते पयसि निजजङ्घापरिमिते भवद्भक्तो गत्वा कपटपटुति नारदमुनिः शनैरुचे नन्दन्तनुजमपीन्दं स्तव बलम् समायावी विष्णोर्हरति भवती याव वसुमतीं प्रभो कष्टं कष्टं किमितमिति तेनाभिकथितः नदन् क्वासौ क्वासा विदिशमुनिना दर्शितपदः भवन्तं सम्प्रापद्धरणिधरमुद्यन्तमुदकात् अहो आरण्योऽयं मृगहिति हसन्तं बहुतरैः दुरुक्तैर्विध्यन्तन्दिति सुतमवज्ञाय भगवन् महीन् दृष्ट्वा दंष्ट्रा शिरसि चकितां स्वेन मनसा पयूधावाधाय प्रसभमुदयुधा वृथविधौ गतापानौ दैत्ये त्वमपि हि गृहीतोन्नतकतः नियुद्धेन क्रीडन् घटकटरवोत्कुष्ठवियता रणालोकौत्सुक्यान् मिलति सुरसङ्घे धृतममुं निरुन्ध्या सन्ध्यातः प्रथममिति दात्रा जगदिके
गतोन्मर्थे तस्मिन् तव खलु गता यान्ति भुवः गताघाताद् भूमौ झटिति पतितायामहह भोः मृतस्मेरास्यस्त्वन्तनुजकुल निर्मूलनक्षणं महाचक्रं स्मृत्वा करभुवि तदा नोरुरुचिषे ततः शूलङ्कालप्रतिमऋषि दैत्ये विसृजति त्वयिच्छिन्तत्येन करकलितचक्रप्रहरणात् समारुष्टो मुष्ट्या सकलु विदुतं स्वां समतनोत् गलन्माये मायास्त्वयि किल जगन्मोहनकरीः भवच्चक्रज्योतिष्कणलवनिबातेन विधुते ततो माया चक्रे विदत घनरोषान्धमनसं गरिष्ठाभिर्मुष्टिप्रहृतिभिर्भिघ्नन्दमसुरम् स्वपादाङ्कुष्ठे श्रवणपदमूले निरवधिः महाकायः सोऽयं तव चरणपादप्रमथितः गलत्रक्तो वक्त्रादपदतृषिभिः श्लाघितहतिः तदा त्वामुत्थामप्रमदभर विद्योतिहृदयाः मुनीन्द्रासान्द्राभिस्तुतिभिरनुवन्नध्वरतनुम् त्वचिन्थो रोमस्वपि कुशगण चक्षुषि कृतं चतुर्होतारोङ्घ्रौ शुकभिवदने चोदरैडा ग्रहाजिह्वायान्ते परपुरुषकर्णे च समसः विभो सोमो वीर्यौ वरद कलदे क्षेप्युपसतः मुनीन्द्रैरिद्यातिस्तवनमुखरैर्मोदितमनाः महीयस्या मूर्त्या विमलतरकीर्त्या च विलसन् स्वदिष्ण्यं सम्प्राप्तः सुखरसविहारी मधुविधो निरुन्ध्यारोहं मे सकलमपि वातालयपते इति श्रीमन्नारायणीये हिरण्याक्षवदवर्णनं नाम त्रयोदशं दशकं समाप्तं नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते अथ चतुर्दशं दशकं कपिलोपाख्यानं समनुस्मृततावकाङ्घ्रियुग्मः समनुः पङ्कजसम्भवाङ्गजन्मा निजमन्तरमन्तरायहीनं चरितन्ते कथयन् सुखन्निनाय समये खलु तत्र कर्धमाख्यः गृहिणच्छाय भवस्तदीयवाचा हृदसर्गरसो निसर्गरम्यं भगवंस्त्वामयुतं समासिषेवे गरुडोपरि कालमेघकम्रं विलसत्केलिसरोजपाणिपद्मम् असितोल्लसिता नौ विभो त्वं वपुराविष्कुरुषे स्म कर्तमाय स्तुवते पुलकावृताय तस्मै मनुपुत्रीन्दयितान्न वापि पुत्रीः कपिलं च सुतं स्वमेव पश्चात् स्वगतिं चाप्यनुगृह्य निर्गतो भूः समनुष्यतरूपया महिष्या गुणवद्या सुतया च देवहूत्या भवतीरितनारदोपदिष्टः समगात्कर्दममागधिप्रतीक्षं मनुनोपहृतां च देवहूतिं तरुणीरत्नमवाप्य कर्दमोऽसौ भवतर्चन निवृतोऽपि तस्यां दृढशुश्रुणया तथौ प्रसादं स पुनस्त्वदुपासनप्रभावात् दयिता कामकृते कृते विमाने वनिताकुलसङ्कुलो नवात्मा व्यहरद्देव पथेषु देवहूत्या शतवर्षमथव्यतीत्य सोऽयं नवकन्या समवाप्य धन्यरूपाः वनयानसमुद्यतोऽपि कान्ताहितकृत्वज्जननोत्सुको न्यवात्सीत् निजभर्तृगिरा भवन्निषेवा निरतायामथ देवदेवहूत्यां कपिलस्त्वमजायथा जनानां प्रथयिष्यन् परमात्मतत्त्वविद्यां वनमेयुषि कर्दमे प्रसन्ने मत सर्वस्वमुपादिशन् जनन्यै कपिलात्मकवायुमन्दिरेश त्वरितं त्वं परिपाहि मां गतौघात् इति श्रीमन्नारायणीये
कपिलोपाख्यानं नाम चतुर्दशं दशकं समाप्तं। नारायणाखिलगुरो भगवन्नमस्ते, नारायणाखिलगुरो भगवन्नमस्ते। अथ पंचदशं दशकं कपिलोपदेशः। मतिरिह गुणसक्ता बन्धकृत्तेष्वसक्ता त्वमृतकृदुपरुन्धे भक्तियोगस्तु शक्तिं महतनुगमलभ्या भक्तिरेवात्र साध्या कपिलतनुरिति त्वन्देवहूद्यैन्यकादीः प्रकृतिमहतहङ्काराश्च मात्राश्च भूतान् यपि हृतपि स साक्षी पूरुषः पञ्चविंशः इति विदित विभागो मुच्यते सौ प्रकृत्या कपिलतनुरुति त्वन्देवहूद्यैन्यकादीः प्रकृतिकदगुणौ कैर्नाच्यते पूरुषोऽयं यति तु सजति तस्यान् तद्गुणास्तम्भजेरन् मदनुभजन तत्त्वालोचनैः साप्यपेयात् कपिलतनुरुति त्वन्देवहूद्यैनकादीः विमलमतिरुपात्तैरासनात्यैर्मदङ्गं गरुडसमधिरूढौ दिव्यभूषायुधाङ्गं रुचितुलिततमालं शीलये तानुवेलं कपिलतनुरिति त्वन्देवहूद्यैन्यकादीः मम गुणगणलीला कर्णनैष्कीर्तनाध्यैः मयि सुरसरितोघ प्रज्ञचित्तानुवृत्तिः भवति परमभक्तिः सा हि मृत्योर्विजेत्री कपिलतनुरुति त्वन्देवहूद्यैन्यकादीः अहह बहुल हिंसा सञ्चितार्थैः कुटुम्बं प्रतिदिनमनुपुष्णन् स्त्रीजितो बाललाली विशतिः गृहसक्तो यातनां मय्यभक्तः कपिलतनुरिति त्वन्देवहूद्यैन्यकादीः युवति जठर किन्नो जातबोधोऽप्यकाण्ठे प्रसव गलित बोधः पीठयोल्लङ्घ्य पाल्यं पुनरपि पदमुह्यत्येव तारुण्यकाले कपिलतनुरुति त्वन्देवहूद्यैन्यकादीः पितृसुरगणयाजी धार्मिको यो गृहस्थः स च निपतति काले दक्षिणाथोपगामी मयि निहितम कामं कर्म धूतपदार्थं कपिलतनुरुति त्वन्देवहूद्यैन्यकादीः इति सुविद्यत् वेद्यान् देवहूतिं कृतनुतिमनुगृह्य त्वं कदो योगिसङ्गैः विमलमतिरथासौ भक्तियोगेन मुक्ता त्वमपि जनहितार्थौ वर्तसे प्रागुदीच्यां परम किमु भूत्या त्वत्पदाम्भोजभक्तिं सकलभयविनेत्रीं सर्वकामोपनेत्रीं पथसि खलु दृढन् त्वन्तद्विधूयामयान्मे गुरुपवनपुरेश त्वय्युपादत्स्व भक्तिम् इति श्रीमन्नारायणीये कपिलोपदेश नाम पंचदशं दशकं समाप्तम्। नारायणाखिलगुरो भगवन्नमस्ते, नारायणाखिलगुरो भगवन्नमस्ते। अथ षोडशं दशकं नरनारायणावतारवर्णनं दक्षयागवर्णनं च। दक्षो विरिञ्च तनयोऽथ मनोस्तनूजां लब्ध्वा प्रसूतिमिह षोडश चापकन्याः धर्मे त्रयोदश तदौ पितृषु स्वधाञ्च स्वाहां हविर्भुजिः सतीं गिरिशे त्वदंशे मूर्तिर्हि धर्मगृहिणी शुशुवे भवन्तं नारायणं नरसखं महितानुभावं यज्जन्मनि प्रमुदिता कृततूर्यघोषाः पुष्पोत्करान् प्रववृषुर्मुनुः सुरौगाः दैत्यं सहस्रकवचं कवचैः परीतं साहस्रवत्सरतपः समराभिलव्यैः पर्यायनिर्मिततपः समरौ भवन्तौ शिष्टैककङ्कटममुन्यहतां सलीलम् अन्वाचरन्नुपतिशन्नपि मोक्षधर्मं त्वं भ्रातृमान् बदरिकाश्रममध्यवात्सीः शक्रोऽथ ते शमतपोपलनिस्सहात्मा दिव्यांगना परिवृतं प्रजिघायमारम्।
कामो वसन्तमलया नीलबन्धुशाली कान्ताकटाक्षविशिखैर्विकसद्विलासैः विध्यन्मुहुर्मुहुरकम्पमुदीक्ष्य च त्वां फिरितस्त्वयाथ जगते मृदुहासभाजा फिरित्यालमङ्कजवसन्तशुभाङ्गनावः मन्मानसन्त्विह जुषध्व विधिब्रुवाणः त्वौ विस्मयेन परितस्तुवतामथैषां प्रादर्शयस्व परिचारककातराक्षीः सम्मोहनाय मिलिता मदनादयस्ते त्वद्दासिका परिमलैः किल मोहमापुः दत्तां त्वया च जगृहुस्त्रपयैव सर्वः स्वर्वासि कर्वशमनीं पुनरुर्वशीं ताम् दृष्ट्वोर्वशीं तव गताञ्च निशम्य चक्रः पर्याकुलो जनिभवन्महिमावमर्शात् एवं प्रशान्तरमणीयतरावतारात् त्वत्तोऽधिको वरद कृष्णतनुस्त्वमेव दक्षस्तु धातुरति लालनया रजुन्तः नाद्यातृतस्त्वयि च कष्टमशान्तिरासीत् येन व्यरुन्धस भवत्तनुमेव शर्वं यज्ञे च वैरपिशुने स्वसुताव्यमानीत् वृद्धेशमर्धितमखस्सतु वृत्तशीर्षः देवप्रसादितहराथतलब्धजीवः त्वत्पूरितक्रतुवरः पुनरापशान्तिं सत्वं प्रशान्तिकर पाहि मरुत्पुरेश इति श्रीमन्नारायणीये नरनारायणावतारवर्णनं दक्षयागवर्णनं चेति षोडशं दशकं समाप्तं। नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते। अथ सप्तदशं दशकम् ध्रुवचरितवर्णनम् उत्तानपादनृपतेर्मनुनन्दनस्य जाया बभूव शुरुचिर्नितरामभीष्टा अन्यासु नीतिरिति भर्तुरनादृता सा त्वामेव नित्यमगदिः शरणं गताभूत् अङ्के पितुः सुरुचिपुत्रकमुत्तमन्तं दृष्ट्वा ध्रुवः किल सुनीतिसुदोधिरोक्ष्यन् आचिक्षिपे किल सुषुःसुतरां सुरुच्या दुस्सन्ध्यजा खलु भवद्विमुखैरसूया त्वन्मोहिते पितरि पश्यति दारवश्ये दूरं दुरुक्तिनिहतः स गतो निजाम्बां सापि स्वगर्मगतै सन्दरणाय पुंसां त्वत्पादमेव शरणं शिशवे शशंस आकर्ण्यसोऽपि भवतर्चन निश्चितात्मा माने निवेद्य नगरात् किल पञ्चवर्षः सन्दृष्टनारदनिवेद्य मन्द्रमार्गः त्वामारराध तपसा मधुकाननान्ते ताते विषण्णहृदयेन करिङ्गतेन श्रीनारदेन परिसान्वितचित्तवृत्तौ बालस्त्वदर्पितमनाक्रमवर्धितेन निन्ये कठोरतपसा किल पञ्चमासान् तावत् तपोबलनिरुच्छ्वसिते दिगन्ते देवार्तितस्त्वमुदयत् करुणार्द्रचेताः त्वत्रूपचित्रसनिलीनमतेः पुरस्तात् आविर्बभूवित विभो गरुडाधिरूढः त्वद्दर्शनप्रमदभारतरङ्गितन्तं दृग्भ्यां निमग्नमिव रूपरसायने ते तुष्टूषमाणवमगम्य कपोलदेशे संस्पृष्टवानसि दरेण तथा दरेण तावत् विबोध विमलं प्रणुवन्तमेनम् आभाषतास्त्वमगम्य तदीयभावं राज्यं चिरं समनुभूय भजस्व भूयः सर्वोत्तरं ध्रुवपदौ विनिवृत्तिहीनम् इत्योचि त्वयि कथे नृपनन्दनोऽसौ आनन्दिताखिलजनूनकरीमुपेदः ते मे चिरं भवदनुग्रहपूर्णकामः ताते गते च वनमादृतराज्यभारः यक्षेण देव निहते पुनरुत्तमेऽस्मिन् यक्षैः स युद्धनिरतो विरतो मनुक्त्या शान्त्या प्रसन्नहृदयात् धनदादुपेदात्
त्वद्भक्तिमेव सुदृढां मौर्णोन्महात्मा अन्ते भवत्पुरुषनीतविमानयातः मात्रा समन्ध्रुवपदे मुदितोऽयमास्ते एवं स्वभृत्य जनपालनलोलधीस्त्वं वातालयातिपनिरुन्धि ममामयौघान् इति श्रीमन्नारायणीये ध्रुवचरितवर्णनं नाम सप्तदशं दशकं समाप्तं। नारायणाखिलगुरो भगवन्नमस्ते, नारायणाखिलगुरो भगवन्नमस्ते। अथ अष्टादशं दशकं पृथुचरितवर्णनं जातस्य ध्रुवकुल एव तुङ्गकीर्ते अङ्गस्य व्यजनिसुतः सवेन नामा तद्दोषव्यथितमस्सि स राजवर्यः त्वत्पादे निहितमनावनङ्गतोऽभूत् पापोऽपि क्षितितलपालनाय वेनः पौराद्यैरुपनिहितः कठोरवीर्यः सर्वेभ्यो निजबलमेव सम्प्रशंसन् भुञ्चक्रे तव यजनान्ययन्यरौत्सीत् सम्प्राप्ते हितकथनाय तापसौखे मत्तोऽन्यो भुवनपतिर्न कश्चनेति त्वन्निन्दावचनपरो मुनीश्वरैस्तैः शापाग्नौ शलभतश दशामनायिवेनः तन्नाशात् खलजनभीरुकैर्मुनीन्द्रैः तन्मात्रा चिरपरिरक्षिते तदङ्गे त्यक्तागे परिमथिता दथोरुदण्डात् दोर्दण्डे परिमथिते त्वमाविरासिः विख्यातः पृथुरिति तापसोपदिष्टैः सूदात्यैः परिणुतभावि भूरिवीर्यः वेनार्त्या कबलितसम्पदं दरिद्रीम् आक्रान्तान् निजधनुषा समामकार्षीः भूयस्तान् निजकुलमुख्यवत्सयुक्तैः देवात्यैः समुचितचारुभाजनेषु अन्नादीन्यभिलषितानि यानि तानि स्वच्छन्तं सुरभितनु मधुतुहस्त्वम् आत्मानैयजतिमकैस्त्वयि त्रिदामन्नारब्धे शततमवाजिमेधयागे स्पर्धालुष्यतमखयेत्यनीचवेषः कृत्वाश्वन्तवतनयात् पराजितोऽभूत् देवेन्द्रं मुहुरिति वाजिनं हरन्तं वह्नौतं मुनिवरमण्डले जुहूषौ वृन्धाने कमलभवे रतो समाप्तौ साक्षात् त्वन्मधुरिपुमैक्षथा स्वयं स्वं तद्दत्तौ वरमुलभ्य भक्तिमेकां गङ्गान्ते विहितपदः कथाभितेव सत्रस्तं मुनिनिवहं हितानि संशन् ऐक्षिष्टासनकमुखान् मुनीन् पुरस्तात् विज्ञानं सनकमुखोत्थितं दधानः स्वात्मानं स्वयमगमो वनान्तसेवी तत्तातृपृथुवपुरीश सत्वरं मे रोगौघं प्रशमय वादके वाहवासिन् इति श्रीमन्नारायणीये पृथुचरितवर्णनं नाम अष्टादशं दशकं समाप्तं। नारायणाखिलगुरो भगवन्नमस्ते, नारायणाखिलगुरो भगवन्नमस्ते। अथ एकोनविंशं दशकं प्राचेतसकथानुवर्णनं पृतोस्तु नप्ता पृथुधर्मकर्मठः प्राचीनबर्हिर्युवदौषधत्रुतौ प्रचेतसो नाम सुचेतसः सुतान् अजीजनत्वत्करुणाङ्कुरानिव पितुः शुश्रूषा निरतस्य शासनात् भवत्तपस्याभिरतादशापि ते पयोनिधिं पश्चिममेत्य तत्तटे सरोवरं सन्दत्तृषुर्मनोहरम् तदा भवत्तीर्थमिदं समागतः भवो भवत्सेवकदर्शनात्रुतः प्रकाशमासाद्य पुरः प्रचेतसाम् उपादिशद्भक्ततमस्तवस्तवम् स्तवञ्च बन्तस्तमिमी जलान्तरे भवन्तमासे विशतायुक्तं समाः भवत्सुखास्वादरसादमीश्वियान् बभूव कालो ध्रुववन्दशीघ्रता तपोभिरेषा मतिमात्रवर्धिभिः
स यज्ञहिंसा निरतोऽपि पावितः पितापि तेषां गृहयादनारदप्रदर्शितात्मा भवतात्मता ययौ कृपाफलेनैव पुरः प्रचेतसां प्रकाशमागाः पदकेन्द्रवाहनः विराजिचक्रादिवरायुधांशुभिः कुजाभिरष्टाभिरुतञ्चितत्युतिः प्रचेतसां तावत याचतामपि त्वमेव कारुण्यभरात्वरानदाः भवद्विचिन्तापि शिवाय देहिनां भवत्वसौरुद्रनुतिश्च कामदा अवाप्य कान्तान् तनयां महीरुहां तया रमध्वन् दशलक्षवत्सरीं सुतोऽस्तु दक्षो ननु तत्क्षणात् च मां प्रयास्यथेतिन्यगतो मुदैवतान् ततश्च ते भूतलरोधिनस्तरून् कृधा दहन्तो द्रुहिणेन वारिताः द्रुमश्च दत्तान् तनयामवाप्यताम् त्वदुक्तकालं सुखिनोभिरेमिरे अवाप्य दक्षं च सुतं कृताध्वराः प्रचेतसो नारदलब्धया धिया अवापुरानन्दपदं तथावितः त्वमीशवातालयनाथ पाहि माम् इति श्रीमन्नारायणीये प्राचेतसकथानुवर्णनं नाम एकोनविंशं दशकं समाप्तं नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते अथ विंशतितमं दशकं ऋषभयोगीश्वरचरितवर्णनं प्रियव्रतस्य प्रियपुत्रभूतात् आग्नेयराजादुदितो हि नाभिः त्वां दृष्टवानिष्टदमिष्टिमध्ये तवैव तुष्ट्यै कृतयज्ञकर्म अभिष्टुतस्तत्र मुनीश्वरैस्त्वं राज्ञस्त्वतुल्यं सुतमर्थ्यमानः स्वयं जनिष्येऽहमिति ब्रुवाणः तिरोदधापर्हिषि विश्वमूर्ते नाभिप्रियायामथ मेरुदेव्यां त्वमंशतो भोर्वृषभाभिधानः अलोकसामान्यगुणप्रभावप्रभाविदादे शेषजनप्रमोदः त्वयि त्रिलोकी भृतिराज्यभारं निधाय नाभिस्सह मेरुदेव्या तपोवनं प्राप्य भवन्निषेवि कदक्किलानन्दपदं पदन्ते इन्द्रस्त्वतु कर्षकृतातमर्षात् ववर्षणास्मिन्न जनाभवर्षे यदा तदा त्वन्निजयोगशक्त्या स्ववर्षमेनद्य तथा सुवर्षम् जितेन्द्रदत्तां कमनीं जयन्तीम् अतोत्वहन्नात्म रथाशयोऽपि अजीजनस्तत्र शतन्तनूजान् येषां क्षितीशो भरतोऽग्रजन्मा न वा भवन् योगिवरा न वान्ये त्वपालयन् भारतवर्षकण्ठान् सैकात्वशीतिस्तव शेषपुत्राः तपोबलाद्भू सुरभूयमीयुः उक्त्वा सुतेभ्यो मुनीन्द्रमध्ये विरक्तिभक्त्यन्वितमुक्तिमार्गं स्वयं गतः पारमहंस्यवृद्धिम् अथा जडोन्मत्तपिशाचचर्याम् परात्मभूतोऽपि परोपदेशं कुर्वन् भवान् सर्वनिरस्यमानः विकारहीनो विचचार कृष्णां महीमहीनात्मरसाभिलीनः शयुवृतङ्गो मृगकाकचर्यां चिरञ्चरन्नाप्यपरं स्वरूपं तवाहृताङ्गकुटकाचले त्वं तापान् ममापाकुरुवादनाथ इति श्रीमन्नारायणीये ऋषभयोगीश्वरचरितवर्णनं नाम विंशतितमं दशकं समाप्तं नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते अथ एकविंशतितमं दशकं जम्बूद्वीपादिषु भगवदुपासना प्रकारवर्णनं मध्योद्भवे भुवैलावृतनाम्नि वर्षे गौरी प्रधानवनिता जनमात्रभाजी शर्वेण मन्द्रनुतिभिः समुपास्यमानं सङ्कर्षणात्मगमतीश्वर संशये त्वां भद्राश्वनामकैलावृतपूर्ववर्षे भद्रश्व
रवोभिर्ऋषिभिः परिणूयमानं कल्पान्तकूटनिगमोद्धरणप्रवीणं ध्यायामि देवहयशीर्षतनुं भवन्तम् ध्यायामि गते हरिवर्षे प्रह्लादमुख्यपुरुषैः परिसेव्यमाणम् उत्तुङ्गशान्तधवलाकृतिमेघशुद्धज्ञानप्रदन्नरहरिं भगवन् भवन्तम् वर्षे प्रतीचि ललितात्मनिकेतुमाले लीलाविशेषललितस्मितशोभनाङ्गम् लक्ष्म्या प्रजापतिसुतश्च निषेव्यमाणम् तस्याः प्रियाय धृतकामतनुं भजे त्वां रम्ये हि यूति खलु रम्यकनाम्नि वर्षे तत्वर्षनाथमनुवर्य सपर्यमाणं भक्तैकवत्सलममत्सु सरहृत्सुभान्तं मत्स्याकृतिं भुवननाथ पचे भवन्तं वर्षं हिरण्मयसमाह्वयमौतराहम् आसीनमधृत् मद्रिधृतिकर्मठकामठाङ्गं संसेवते पितृगणप्रवरोर्यमायं तन्त्वां भजामि भगवन् परचिन्मयात्मन् किञ्चोत्तरेषु पुरुषु प्रियया धरण्या संसेवितो महितमन्द्रनुतिप्रभेदैः दंशाग्रगृष्टगणपृष्ठगरिष्ठवर्ष्मा त्वं पाहि विज्ञनुतयज्ञवराहमूर्ते यां यां दिशं भजति किं पुरुषाख्यवर्षे संसेवितो हनुमता धृतभक्तिभाजा सीताभिराम परमाद्भुतरूपशाली रामात्मकः परिलसन् परिपाहि विष्णो श्रीनारदेन सह भारतकण्ठमुख्यैः त्वं साङ्ख्ययोगनुदिभिः समुपास्यमानः आकल्पकालमिह साधुजनाभिरक्षि नारायणो नरसखः परिपाहि भूमन् प्लाक्षेर्करूपमयि सा शाल्मल इन्दुरूपं द्वीपे भजन्ति कुशनामनिवह्नि रूपं क्रौञ्चेम्बुरूपमथ वायुमयं च शाके त्वां ब्रह्मरूपमयिमपि पुष्करनाम्नि लोकाः सर्वैर्ध्रुवादिभिरुडुः प्रकरैर्ग्रहैश्च उच्छादिकेष्ववयवेष्वपि कल्प्यमानैः त्वं शिंशुमारवपुषा महतामुपास्यः सन्ध्यासुरुन्धि नरकं मम सिन्धुशायिन् पातालमूलभुविशेषतनुं भवन्तं लोलैककुण्डलविराजिसहस्रशीर्षं नीलाम्बरं धृतहलं भुजकाङ्गनाभिः जुष्टं भजे जुष्टं भजे हरगतान् गुरुगेहनाथ इति श्रीमन्नारायणीये जम्बूद्वीपादिषु भगवदुपासना प्रकारवर्णनं नाम एकविंशतितमं दशकं समाप्तं नारायणाखिल गुरो भगवन् नमस्ते नारायणाखिल गुरो भगवन् नमस्ते अथ द्वाविंशतितमं दशकम् अजामिलोपाख्यानम् अजामिलो नाम महीसुरः पुरा चरन् विभो धर्मपथान् गृहाश्रमी गुरोर्गिराकाननमेत्य दृष्टवान् सुधृष्टशीलां कुलटां मदाकुलां स्वदः प्रशान्तोऽपि सता हृताशयः स्वधर्ममुत्सृज्य तया समारमन् अधर्मकारी दशमी भवन् पुनः दथौ भवन्नामयुते सुते रतिं समृत्युकाले यमराज किङ्करान् भयङ्करां स्त्रीनभिलक्षयन् धिया पुरामनाक्वत्स्मृतिवासनाफलात् जुहावनारायणनामकं सुतं दुराशयस्यापि तदात्वनिर्गतत्वदीयनामाक्षरमात्रवैभवात् पुरोभिपेतोर्भवतीयपार्षताः चतुर्भुजाः पीतपटा मनोरमाः अमुञ्च सम्पाश्य विकर्षतो भटान् विमुञ्चते त्यारो दुर्बलादमी निवारितास्ते च भवज्जनैः
पापैस्तदा तदीयपापन्निखिलन्यवेदयन् भवन्तु पापानि कथन्तु निष्कृते कृतेऽपि भो दण्डनमस्ति पण्डिताः न निष्कृतिः किंविदिता भवातृषा इति प्रभो त्वत्पुरुषा भवाशिरे श्रुतिस्मृतिभ्यां विहिता व्रतादयः पुनन्ति पापन्न लुनन्ति वासनाम् अनन्तसेवा तु निकृन्तति त्वयि इति प्रभो त्वत्पुरुषा बभाषिरे अनेन भूजन्म सहस्रकोटिभिः कृतेषु पापेष्वपि निष्कृतिः कृता यदग्रहीणाम भयाकुलो हरेः इति प्रभो त्वत्पुरुषा भवाशिरे नृणाम बुद्ध्यापि मुकुन्दकीर्तनं दहत्यगौघान् महिमास्य दातृषः यदाग्निरेधांसि यथौक्षथं गतान् इति प्रभो त्वत्पुरुषा बभाषिरे इति ऋतैर्याम्य भटैरपाश्रुते भवद्भटानां च गणेति रोहिते भवत्स्मृतिं कञ्चन कालमाचरन् भवत्पदं प्रापि भवद्भटैरसौ स्वकिङ्करा वेदन शङ्कितो यमः त्वदङ्घ्रिपक्तेषु न गम्यतामिति स्वकीयभृत्या न शिशिक्षतुच्छैः सदेव वातालयनाथ पाहि माम् इति श्रीमन्नारायणीये अजामिलोपाख्यानं नाम द्वाविंशतितमं दशकं समाप्तं नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते अथ त्रयोविंशतितमं दशकं दक्षचरितं चित्रकेतूपाख्यानं च प्राचेतसस्तु भगवन्न परो हि दक्षः त्वत्सेवनौ व्यधितसर्गविवृद्धिकामः आविर्बभूवि ततदालसदष्टबाहुः तस्मै वरन्दति तथाञ्च वधूमसीग्ने तस्यात्मजास्त्वयुदमीश पुनः सहस्रं श्रीनारदस्य वचसा तव मार्गमापुः नैकत्र वासमृषये च मुमोच शापं भक्तोत्तमस्तु ऋषिरनुग्रहमेव मेने षष्ट्या ततो दुहितृभिः कुलौघान् दौहित्रसूनुरथ तस्य स विश्वरूपः त्वत्स्तोत्रवर्मितमजाभयतीन्द्रमाजौ देवत्वदीयमहिमा खलु सर्वजैत्रः प्राक्षूरसेन विषये किल चित्रकेतुः पुत्राग्रही नृपतिरङ्गिरसः प्रभावात् लब्ध्वैकपुत्रमथ तत्र हते सपत्नी सङ्घैरमुख्यतवशस्तव माययासौ तन्नारदस्तु सममङ्गिरसादयालुः सम्प्राप्य तावतुपदर्श्य सुतस्य जीवं कस्यास्मि पुत्र इति तस्य गिरा विमोहं त्यक्त्वा त्वदर्चनविधौ नृपतिं ययुङ्क्त स्तोत्रं च मन्त्रमपि नारदतोऽथ लब्ध्वा तोषाय शेषवपुषो ननु ते तपस्यन् विद्याधराधिपतितां स हि सप्तरात्रे लब्ध्वाप्यकुण्ठमतिर्नवभजद्भवन्तं तस्मै मृणालधवलेन सहस्रशीर्ष्णा रूपेण बद्धनुतिसिद्धगणावृतेन प्रादुर्भवन्न चिरतो नुतिभिः प्रसन्नः दत्त्वात्मतत्त्वमनुगृह्य तिरोधथाथ त्वद्भक्तमौलिरथसोऽपि च लक्ष्यलक्ष्यं वर्षाणि हर्षुमलना भुवनेषु कामं संकापयन् गुणगणं तव सुन्दरिभिः सङ्गातिरेकरहितो ललितं चचार अद्यन्तसङ्गविलयाय भवत्प्रणुन्नः नूनं रुभ्यगिरिमाभ्यमहत्समाजे निःशङ्गमङ्गकृतवल्लभमङ्गजारिं तं शङ्करं परिहसन्नु मयाभिषेपे निःसम्प्रमस्त्वयमयाचितशापमोक्षः रुद्रासुरद्वमुपगम्य सुरेन्द्रयोधी भक्त्यात्मतत्त्वकथनैः समरे विचित्रं शत्रोरभिप्रममपास्य कथौ पतन्ते
त्वत्सेवनेन दिथिरिन्द्रवधूत्यतापि तान् प्रत्युतेन्द्र सुहृतो मरुतोऽभिलेभे दुष्टाशयेऽपि शुभदैव भवन्निषेवा तत्तादृशस्त्वमव मां पवनालयेश इति श्रीमन्नारायणीये दक्षचरितं चित्रकेतूपाख्यानं चेति त्रयोविंशतितमं दशकं समाप्तं। नारायणाखिलगुरो भगवन्नमस्ते। नारायणाखिलगुरो भगवन्नमस्ते।